नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं भारतीयवैज्ञानिकाः इत्यस्य विषयस्य तृतीयभागस्य विषये आलोचनां कुर्मः। एतस्य तृतीयभागस्य विषयस्य नाम अथवा वैज्ञानिकस्य नाम भवति धन्वन्तरी। तर्हि आयान्तु विषयारम्भं कुर्मः। अस्माकं भारतवर्षे आयुर्वैदिकौषधविज्ञानस्य देवता नाम्न्या धन्वन्तरी विदिता। तमेव आरोग्यदेवनाम्ना केचिद्ब्रुवन्ति। तस्य औषधज्ञानस्य प्रशंसा पुराणेष्वपि उपलभ्यते। प्रतिवर्षं दीपावल्याः दिनद्वयात् प्राक् कार्तीकमासस्य कृष्णपक्षत्रयोदशी दिवसः तस्य स्मृतौ धन्वन्तरी दिवसः नाम्ना समग्रे भारतवर्षे आडम्बरेण शाकं परिपाल्यते। दिनेऽस्मिन् न केवलं वैद्यगणाः अपितु प्रतिजनाः आरोग्यदेवरूपेण आराधयन्ति। धन्वन्तरिणः जन्मविषये नैकाः कथाः प्रचलिताः सन्ति। तासु कथासु मुख्यरूपेण द्वे कथे प्रधाने भवतः। प्रथमा कथा यत् देवदानवयोः मध्ये संग्रामः सञ्जातः। तदनु देवदानवाः समुद्रं मन्थनम् अकुर्वन्। तस्मात् समुद्रात् 14 रत्नानि समागतानि। तेषु रत्नेष्वपि धन्वन्तरी अन्यतमः भवति। स धन्वन्तरी विष्णोः अंशविशेषः तथा भगवतः शिवस्य कृपापात्रश्चेति मन्यते। एताभ्यां विष्णुशिवाभ्यां धन्वन्तरी ज्ञानद्वयम् आप्तवान्। एकं तु सुस्थः सन् दीर्घायुप्रापणस्य ज्ञानं, द्वितीयं तु रोगाणामवरोधनं तदुपचारज्ञानं चेति। द्वितीयकथायाः अयमेवाभिप्रायः यत् एकदा गलवन ऋषिः पूजार्थमेकं विशेषप्रकारकं कुसुमम् अन्वेषयन् आसीत्। सम्पूर्णमेव अरण्यम् अन्विष्टवान्, परन्तु कुत्रापि तादृशं पुष्पं नैव आप्नोत्। अतः अन्तिमे असफलः सञ्जातः। तदनु श्रान्तः सन् पिपासया आतुरो अभूत्। तस्य गला शुष्का जाता। अतः अरण्यादागमनात् परम् अपश्यन् मार्गे यत् काचित् वैश्यजातीया युवती कलशे जलं पूरयित्वा नयन्ती अस्ति। तस्याः नाम वीरभद्रा इति। यदा गलवान् तामेव जलमयाचत तदा सा जलं पायितवती। जलपानात् परं ऋषिः प्रसन्नः सन् तामेव वीरभद्राम् आशीर्वादम् अददात् यत् भगवान् त्वामेतादृशं पुत्रं दास्यति।
यत् प्रकाशेन समग्र संसारः प्रकाशमानः भविष्यति। अनेन आशीर्वादेन वीरभद्रा चिंतिता जाता। किमिति चेत् सा तु अनुरूढा आसीत्। तस्याः चिन्तायाः कारणमधिकम् अवर्धत। अतः सा ऋषेः सविधे सर्वमेव विषयं प्राकाशयत्। तत्पश्चात् ऋषिः गलवान् वीरभद्रां स्वाश्रमम् आनयिषीत्। तत्पश्चात् घासस्य एकां मूर्तिं निर्माय वीरभद्रायाः कोले अस्थापयत्। पुनश्चायुर्वेदस्य महान्तं ज्ञातारं धन्वन्तरीणं स्मृत्वा मन्त्रं पपाठ। कञ्चित् क्षणात् परं घासमूर्तिः एकबालमूर्तिरूपेण परिवर्तिता जाता। इत्थमेव धन्वन्तरी संसारे अवततार। भागवतानुयायी ज्ञायते यत् धन्वन्तरी मस्तके अमृतकलशं धृत्वा समुद्रात् एव अवतीर्णवान्। अन्येषु ग्रन्थेषु दृश्यते यत् ब्रह्मणा रचितायुर्वेद ग्रन्थाः इन्द्रः अश्विनीकुमाराभ्याम् अध्यविशत्। व्याधिनाम् अवरोधनाय धन्वनामकं देवं पृथिवीं प्रेषयामास। स आयुर्वेद संबंधी विषयं सम्यक्तया अन्वेषयामास। तथा पूर्वादेव आयुर्वेदस्य ज्ञातविषयं जनानां कृते बोधयामास। अस्मादेव कारणात् धन्वन्तरीणम् आयुर्वेदस्य प्रवर्तकाः इति मनुते। भारते अवतरत् अयं धन्वाः धन्वन्तरी नाम्ना प्रसिद्धिम् अगच्छत्। धन्वन्तरिणः स्थानमस्माकं काल्पनिकेश्वरस्य सदृशं भवति। कविराज रत्नाकर शास्त्री अलिखत यत् ज्ञानशक्तिभ्यां संसारस्य सेवा एव तद्वंशस्य प्रतिज्ञा आसीत्। अस्याः प्रतिज्ञायाः सिद्ध्यर्थं धन्वन्तरी आसंसारामेनं व्यापृतवान्। अस्माद् भारतीयाः अवतार पुरुषरूपेण तमेव धन्वन्तरीणं सम्मानयन्ति चिन्तयन्ति च। तस्मादेव कालात् अद्यावधि यावत् भारतीयाः तमेव धन्वन्तरीणं भगवद्रूपेण पूजयन्ति। लोकमान्य बालगंगाधर तिलक महोदयः धन्वन्तरीणाः काल संहिता काल इति मनुते। तच्च 6075 ईशापूर्वमिति मन्यते। सुश्रुतः वदति यदीन्द्र भारद्वाजाभ्याम् आयुर्वेदस्य ज्ञानमाप्तवान् इत्ययं विषयः हरिवंशपुराणेऽपि समुपलभ्यते। धन्वन्तरी आयुर्वेदस्य अष्टांगं व्यापकरूपेण बोधयामास। निस्सन्देहेन वक्तुं पारयामः यत् धन्वन्तरी शुकीय अपार बुद्धि विशिष्टौषध रत्नाभ्याम् अमृतस्य आविष्कारमकारयत्। यस्मात् कारणात् दीर्घजीवी लालसायां देवाः अपि चिकित्सा प्राप्त्यर्थं
तमेव धन्वन्तरीणं प्रति समाजग्मुः अस्मान्निदानात् स धन्वन्तरी एव आदिदेवाः इति विद्वांसाः आमनन्ति। सुश्रुतसंहितायाः सुप्रसिद्धटीकाकारः दल्हनः अलिखत यत् देवाः अपि प्रागेव जीवनचक्रान्मुक्तिं न प्रापुः, किन्तु धन्वन्तरी तानेव अमरत्वमकारयत्। अस्मात् कारणात् धन्वन्तरी मस्तके अमृतमानीय समुद्रादागतवान् स्यादिति संभाव्यते। समाजस्य सेवाविष्काराभ्यां स ईश्वरस्य पदवीम् अवाप्नोत्। कविराज रत्नाकर शास्त्रिणा लिखितं यत् प्राचीन काले समाजे ये महान्ताः सेवकाः आसन् तेषां सेवकानां सम्मानम् अप्यकारयत्। यज्ञेषु भागाः नेयाः इत्ययं नियमः कारितः। अयमेवावसरः धन्वन्तरिणा अपि प्राप्तः। धन्वन्तरिणः विवाहः अश्विनीकुमारयोः तिसृभिः कन्याभिः साकम् अभवत्। ताभ्यः तिस्रकन्याभ्यः 14 सन्तानाः समुत्पन्नाः आसन्। धन्वन्तरी आयुर्वेद ज्ञानस्य शिक्षाम् अनेकान् शिष्यान् प्रायच्छत्। तत्प्रधान शिष्याः भवति सुश्रुताः। सुश्रुताः स्वस्य सुश्रुत संहितायां धन्वन्तरीणः ज्ञानप्रतिभयोः विषये उल्लेखयामास। भारते स आयुर्वेद विज्ञानस्य महान् विद्वान् इति मनुते अद्यापि। उच्चकोटिकवैद्यानां कृते सम्मानं धन्वन्तरी नाम्ना एव प्रदीयते। धन्वन्तरी संप्रदायस्य आचार्यौ दिवोदास सुश्रुतौ च स्पष्टरूपेण ऊचतुः यत् धन्वन्तरीणः आयुर्वेदस्य ज्ञानम् अवर्णनीयं भवति, परन्तु तत्र सुश्रुतसंहिता शल्यप्रधानः ग्रन्थः भवति। परन्तु तत्र स्पष्टरूपेण लिखितमस्ति यत् धन्वन्तरी अष्टाङ्गस्य अनुपमवेत्ता अनुसन्धाता चासीत्। स चिकित्सायाः प्रत्येकं क्षेत्रे स्वकल्पनीयं शोधकार्यं कृत्वा सफलताम् आप्नोत्। स स्वास्थ्यरक्षा तथायुर्वेद ग्रन्थयोः द्रव्ययोः उपरि शोधकार्यम् अकरोत्। स्वभाव व्याधिस्तथा प्रतिवेदनीय रसायनाभ्यां साकम् अनेक रसायनानाम् आविष्कारम् अप्यकरोत्। स्वाभाविक व्याधीनां जरा मृत्यु शैत्यादीनां दूरीकरणाय आयुर्वर्धकः आसीत्। जनाः अपि 100, 300, 500 वर्षाणि यावत् अजीवन्। अमृतस्य प्रयोगः धन्वन्तरीणः सर्वश्रेष्ठाविष्कारासीत्। सुश्रुतसंहितायाः चिकित्सा प्रभागे लिखितमस्ति
यत् ब्रह्मादय देवाः सोमनामकरसं निर्मितवन्तः तदुद्देश्यं जरामृत्युनिवारणमासीत् तद्विधानं त्वामहं वक्ष्यामि। वेद पुराणानाम् अलंकार शैल्या गुम्फनं धन्वन्तरेण गाथा रूपेण कृतम्। अवश्यमेव प्राचीनैतिहासिकी च भवति। अयम् अद्य अगदङ्करः इत्युक्ते चिकित्सकः देवचिकित्सकयोः अश्विनीकुमारयोः परवर्त्यासीत्। तर्हि आदौ अश्विनीकुमारौ द्वौ एव आस्ताम्। अश्विनीकुमाराभ्यां परं धन्वन्तरी एव आसीत्। किन्तु चिकित्साशास्त्रिभ्यः पूर्ववर्त्यासीत्। लोकमान्य तिलकः ग्रहाणां स्थित्यनुगुणं तस्य कालः 6075 ईशा पूर्वमिति निर्धारयामास। किन्तु ग्रहाणां स्थितेः प्रायशः 30,000 वर्षेष्वावर्तनं जायते। अतः धन्वन्तरीणः कालः इतोपि 30,000 उत 60,000 वर्षेभ्यः प्राक् कदाचित् भवेत्। पुरातत्व विभागद्वारा अस्य निर्णयः भवितुं शक्यते इति। अद्य एतावत् पर्यन्तं तृतीयभागस्य इत्युक्ते धन्वन्तरीणः विषये वयम् आलोचनां कृतवन्तः। श्वः चतुर्थभागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।